लोटा लो छोटे वाला लाना लोटा इतना बड़ा अब बोलते हमरा से कहला दूध देती का दूध चढ़ा नहीं ना रही इसमें डाल देना पीतल वाला ला छोटी लोटी ना छोटी वो लोटी हाय वाला हाँ अपना शक्ल का दिखा दीजिए वीडियो कॉलिंग शक्ल सुनो दिखा रही है नहीं आ रही है अभी इसको रोक के रखे हैं डालिए नमः शिवाय जपिएगा नहीं ठीक पकड़े हैं आप बोलिए शंकर भगवान की जय मैया पार्वती की जय थोड़ी गणानंत्वा गणपति गं गवामहे प्रियानंत्वा प्रियपति गं गवामहे निधेनान्त्वा निधिपति गं गवामहे वसो ममयाहं जानि ग्रवधम्मं त्वमजासि ग्रवधम्मा गायत्रे तिष्ठु जगत्पते अनुछन्दहं त्रिपदा चतुर्थं पदाः शोचभिं सम्मन्तु त्वा त्रिपदा चतुर्थं पदायहं त्रिससाध्याः छन्दः शोचभिः सम्मन्तु त्वां सहस्रोमाक्षदन्तया वितः सहस्रोरिषिं सप्तदिव्या परोहिता पन्था मनोधिरहं रथानं भाविरस्यः ॐ जजाग्रतो दोरमुदेति देवं तस्यः तथैव देगं दुरङ्गमं ज्योतिरेखं तन्मे मनः शिवसङ्कल्पमस्तु येन क्रमण्यः मनीषो जज्ञाता सुतवितामहे तस्वोदयम् एकादशासयं वासयो मनीषभ्यो यज्ञत्वयामाधिरागम् अधपूर्वं माक्षमन्तः प्रजानां तन्मे मनः शिवसङ्कल्पमस्तु यज्ञप्रज्ञानं विमतोऽभ्यया ज्योतिषं प्रजासो अस्मिन् पात्राणां च कृष्णसो क्रमण्यः तन्मे मनः शिवसङ्कल्पमस्तु एदं भूतभ्यं भुवस्यहं परिहृत्वा तामृतसोमो देव्यः श्रवासा सतविशते सप्तहोतं तन्मे मनः शिवसङ्कल्पमस्तु अस्मिन् ऋचः सामोजसे अस्मिन् प्रतिष्ठानं रथानां भाविरस्य गोङ्मा अस्मिन्नातो दिव्यातयं प्रजापते ग्रभे अन्तक्षतामविद्यमहे शिवसङ्कल्पमस्तु शुचा ऋचा स्थिरो निवर्णयामासु सचन्द्रमानो दिवसे सचातामां दिवसा शतविक्षते महे पुरुषं महम् ॐ सहस्रशीर्षा पुरुषः सहस्राक्षा सहस्रपादं सभो विभं शतसङ्कुलं मा पुरुषेण वेदगं सर्वं जज्भूतं जजभाग्यं मा उदामृतवसे सानो जदन्यातिरोहतिः एतावाणस्य महिमातो जायञ्च पुरुषः पादोस्य विश्वाभूतानि त्रिपादस्वामृतं जवे त्रिपादोऽध्योदयत्पुरुषः पादोऽसेहं भवत्पुनः ततो विक्रन्ति वामकासनासने ततो विराज जायते विराजो अतिपुरुषः स जातो अतरिशिष्यः विमतो पुरः तस्मात् जज्ञा सर्वभूतः समृतं वृक्षराज्यं मापसो अस्थं चक्रे स्वाध्यानारण्यः ब्रह्मणेस्यहं तस्मात् जज्ञा सर्वभूतः सामानि जजिरे छन्दांसि गों जजिरे तस्मात् अजावयः त्वं जय सहस्रः तसलोमं जामितस्यः पुरुषं मोतसतु सा देवानं साध्यः ऋषिगों कदिधाम् अकल्पयन्यः मुखशं किमं बाहोचते ब्राह्मणोऽस्य मुखमासे बाहो राजन्यः गिरतः ऊरम् जन्मैस्यः पद्याभ्यों शूद्रो अजायतः चन्द्रमा मनसो जातचक्षोः सूर्यो अजायतः श्रोत्रा प्राणस्य मुखायग्निरजायतः नाभ्यायासेदन्तरिक्षगों शिष्णोभ्योः समवर्तता पद्याभ्यो भो मृजसः श्रोतास्तथा लोकाः अकल्पयन्यः जत्पुरुषेण हविखां देवाजज्ञमतं वसन्तो शासे राजन्यः ग्रीष्मैक्मः सर्धभिः सप्ताशासे सन्परिधः सप्तसमिधा कृतः देवा जयन्तं मायवर्धनं
पुरुखं महायज्ञेन जगमयजन्त देवास्थानिं धर्माणि प्रथमान्यः संज्ञाकेहनागं महिमानहं सजन्तत पूर्वे साध्याः सन्ति देवः अदभ्यः सन्निवृत्ता पृथिव्यां सजा सतविक्षाग्रं तस्मै साधुस्ताधि